नमस्कार मित्राणि शुभसन्ध्या। तो OSSTET विंशति द्वाविंशतिवर्षस्य ये छात्राः सन्ति तेषां कृते एव इदं सत्रं महत्त्वपूर्णं भवति। अद्य अस्माभिः अत्र चर्चा कुर्मः एव संस्कृतशिक्षणस्य उद्देश्यानां सम्पर्के। संस्कृतशिक्षणस्य किम् उद्देश्यमस्ति, तत्र उद्देश्यानां विभागीकरणमपि कुर्मः। पूर्वं वयं तत्र प्रथमान्वितेः संस्कृतशिक्षणस्य महत्त्वम् इत्युक्ते संस्कृतशिक्षणस्य किं महत्त्वम् अस्ति, विद्यालयस्तरे तस्य महत्त्वं किं भवति, विश्वविद्यालयस्तरे तस्य महत्त्वं किं भवति इत्यादि विषये चर्चां कृतवन्तः आसन्। सम्प्रति वयं संस्कृतशिक्षणस्य उद्देश्यं किम् अस्ति, विद्यालयशिक्षाक्षेत्रे संस्कृतशिक्षणस्य किम् उद्देश्यम् अस्ति तस्मिन् विषये एव चर्चामेव कुर्मः एव। हितोपदेशविषये अपि ह्यः अहम् एकं स्वतन्त्रं वीडियों कृतवान्, तदपि भवन्तः द्रष्टुम् अर्हन्ति। लिङ्क् उपरि ऐ बटन् मध्ये उपलभ्यते। यदि भवन्तः नूतनाः सन्ति तर्हि संस्कृतशिक्षकनियुक्तिसम्पर्क्य सूचनाः प्राप्तुं भवन्तः इन्स्टाग्राम् मध्ये माम् अनुकरणं कर्तुम् अर्हन्ति। वीडियो सम्पर्क्य यत् किमपि PDF अस्ति तत् सर्वं प्राप्तुं भवन्तः इन्स्टाग्राम् मध्ये मामपि अनुकरणं कर्तुम् अर्हन्ति। तत्र इन्स्टाग्राम् मध्ये संस्कृत मीडियम् इति अस्ति, तत्र भवन्तः प्रविश्य सर्वं द्रष्टुं शक्नुवन्ति एव। संस्कृतशिक्षणस्य सामान्यं महत्त्वम् एतत् सन्दर्भे गतदिने चर्चा अभवत् एव। उद्देश्यानां सम्पर्के सम्प्रति वयं चर्चां कुर्मः एव। पश्यामः चेत् भारते, समग्रभारते मुख्यतः 82,700 भाषाः सन्ति। यया भाषा विश्वे इत्युक्ते भारतवर्षे वदामि, भारते 82 इत्युक्ते 782 भाषया जनाः वार्तालापं कुर्वन्तः सन्ति इति नाम 2011 मध्ये एव सर्वकारपक्षतया प्रकाशनम् अभवत्। जनगणनासमये एव तत्र सर्वकारः उद्घोषयति यत् भारते 82 भाषया एव जनाः वार्तालापं कुर्वन्ति इति। यथा उत्कले पश्यन्तु, उत्कलः एकः प्रदेशः अस्ति, तत्रत्य मातृभाषा अस्ति ओडिया इति। किन्तु तथापि तत्र किं भवति, ओडियाभाषया सह जनाः इतोपि कया भाषया वार्तालापं कुर्वन्ति। यदि सम्बलपुरभागं गच्छन्ति चेत् तत्र सम्बलपुरी इति भाषा भवति, तेषां भाषा अपि किञ्चित् भिन्नं भवति। यदि ये सान्ताळजनाः सन्ति तेषां भाषा अपि भिन्नं भवति, कुई इति एका भाषा अपि भवति। अतः 782 इति आश्चर्यकरविषयः न भवेत्। तथापि तेषु नाम 82,700 भाषासु एव केवलं 63 भाषा इत्युक्ते अत्र वक्तुं शक्नुमः 63 भाषाः सन्ति। 63 भाषया नाम इत्युक्ते किं भवन्ति, अणभारतीयभाषा इत्युक्ते अस्माकं वैदेशिकभाषाः, यथा चैनीस् इति चिन्तयतु, जापानीस् चिन्तयतु, एवं प्रकारेण 63 भाषाः सन्ति। याः भाषा वैदेशिकभाषाः इत्युक्ते विदेशतः आगत्य अत्र जनाः वदन्ति। जर्मनीस् मध्ये भाषा अस्ति, इङ्ग्राजि अस्ति, इङ्ग्राजि मध्ये अपि अमेरिकन् इङ्ग्लिश् इति अस्ति, इति भिन्नभिन्नरूपेण वर्तन्ते। अतः अणभारतीयभाषाणां संख्या का अस्ति, 63 भवति। यद्यपि 82,700 भाषाः सन्ति, तथापि केवलं 15 भाषाः सन्ति। 15 इत्युक्ते 15 इति वक्तुं शक्नुमः एव। यया भाषया वयं केवलं लेखनकार्यं कुर्मः। यथा पश्यन्तु, हिन्दी एका लिपि अस्ति, इङ्ग्राजि एका लिपि अस्ति, अस्तु, तद्वदेव ओडिया इति एका लिपि अस्ति। अन्य तद्वदेव प्रायः कति लिपयः सन्ति इत्युक्ते 15 लिपयः सन्ति, येन वयं लेखनकार्यं कुर्मः इति सः अत्र वदति। सर्वे एकवारं सर्वकारः पश्यति देशस्य स्वाधीनतायाः परं भारतं तु भिन्नभिन्न नाम किं भाषादृष्ट्या प्रदेशानां निर्माणम् अभवत्, किन्तु अत्र संस्कृतभाषाभाषी जनानाम् एव प्रदेशः नास्ति। अतः संस्कृतभाषया विकासार्थं वयं किं कर्तुं शक्नुमः, यथा संस्कृतमस्ति तद्वदेव उर्दुभाषा अस्ति, उर्दुभाषा अपि तद्वदेव कस्यापि प्रदेशस्य प्रथमभाषा नास्ति। अतः सर्वकारः अत्र चिन्तयति, उर्दु तु नैकेषु स्थानेषु जनाः वदन्तः सन्ति, किन्तु संस्कृतं तु न कुत्रापि कः अपि वदति। अतः संस्कृतभाषायाः कृते किं कुर्मः, तत्र बहु चिन्तनं कृत्वा 1956 तमवर्षे एव त्रिभाषासूत्रम् इति एकं नाम वक्तुं शक्नुमः इति नियमं ते शिक्षाक्षेत्रे एव आनयन्ति। तत्र स नियमः किं वदति, त्रिभाषा इत्युक्ते भाषात्रयं। प्रथमभाषा मातृभाषा भवेत् बालस्य, अथवा हिन्दी इति, यदि हिन्दीभाषी जनाः सन्ति तत्र हिन्दी भवेत्। द्वितीयभाषा कापि तत्र भारतीयभाषा, शास्त्रीयभाषा इति वक्तुं शक्नुमः। नूतनरूपेण भारतीयभाषा इत्युक्ते संस्कृतं भवतु, यदि तत्र मातृभाषा ओडिया अस्ति तत्र हिन्दी अपि भवितुम् अर्हति, अथवा इङ्ग्राजि भवितुम् अर्हति। तृतीयभाषारूपेण संस्कृतम् स्थापयतु, अन्यथा प्रथमद्वितीया या भाषा नास्ति तां भाषां स्थापयतु इति वदति एव। तत् त्रिभाषासूत्रम् एव कदा आगच्छति, 1956 तमवर्षे एव तत्र सर्वकारः उद्घोषयति एव। तस्मिन् समये सेण्ट्रल् अड्वैजर् बोर्ड् आफ् एजुकेशन् नाम तत्रैव तस्मिन् समये वदति यत् किं त्रिभाषासूत्रमेव सर्वकारः आनयतु इति। अनन्तरं
तत्र शिक्षा आयोग इत्युक्ते एजुकेशन् कमिशन् मध्ये किं करोति प्रवेशं कृत्वा CBSE मध्ये नाम संस्कृतभाषायाः महत्त्वं स्थापयितुं विद्यालयस्तरे एव संस्कृतभाषया आरम्भं करोति एव। इत्युक्ते इदानीं यदि भवन्तः CBSE मध्ये पश्यन्ति तत्र CBSE मध्ये संस्कृतम् अनिवार्यं भवति एव। तृतीयभाषारूपेण तत्र CBSE मध्ये नाम षष्ठी सप्तमी अष्टमी कक्षापर्यन्तं संस्कृतम् एक अनिवार्यविषयरूपेण एव पाठयन्ति एव। अग्रे अपि इदानीं तत् सर्वकारः चिन्तयति द्वादशी कक्षापर्यन्तं संस्कृतम् अनिवार्यविषयरूपेण कथञ्चित् भवतु इति। अस्तु, अग्रे पश्यामः चेत् अस्माकं शिक्षणस्य उद्देश्यं किम् अस्ति। अत्र उद्देश्यमध्ये दकारे यत् किं भवति एकारे तत् अहं सर्वदा विस्मरामि एव। उद्देश्यं विषये किं भवति व्यवहारकौशलप्राप्तिः, पुनश्च शिक्षणस्य उद्देश्यं किम् अस्ति अस्माकं व्यवहारकौशलप्राप्तिः। स यथा जीवति तत्रैव परिवर्तनं भवतु, तस्य व्यवहारे एव परिवर्तनम् आगच्छतु, एतत् प्रारम्भिकलक्ष्यमस्ति। द्वितीयं भवति प्रभाव उत्पादकता। शिक्षणद्वारा स समाजे प्रभावं स्वस्य स्थापयतु, स्वस्य उन्नतिं करोतु, एतदेव द्वितीयं लक्ष्यम् एव भवति एव। उद्देश्यं यदि पश्यामः चेत् उद्देश्यमिति शब्दम्, अत्र उद्देश्यमिति शब्द उत् उपसर्गपूर्वकं दिस् धातुः कर्मणि ण्यत् प्रत्ययेन सह उद्देश्यमिति शब्दं निष्पन्नं भवति। इत्युक्ते उत् उपसर्गपूर्वकं दिस् धातु अनन्तरं कर्मणि ण्यत् प्रत्यययोगेनैव उद्देश्यमिति शब्दः निष्पन्नः भवति। यस्य अर्थः किम् अस्ति, दिशानिर्देशीकरणम् इति। इत्युक्ते दिशां दर्शयति, दिशाम् इत्युक्ते मार्गं दर्शयति, लक्ष्यं प्रति प्रेरयति च। एतदेकवारं सम्यक् रूपेण अवगच्छन्तु। उद्देश्यं सर्वदा किं करोति, लक्ष्यं प्रति प्रेरयति। तस्य अस्माकं लक्ष्यं किमस्ति, शिक्षकः, संस्कृतशिक्षकः इति अस्माकं लक्ष्यमस्ति एकः। तदर्थं सः किं करोति, दिशां दर्शयति, कः समुचितमार्गः, तां दिशां सः दर्शयति, कः दर्शयति, उद्देश्य दर्शयति। पुनश्च लक्ष्यं प्रति सः किं करोति, प्रेरयति। यदि अहं भिन्नमार्गेण गच्छामि अथवा कुकार्यं करोमि तर्हि सः किं मां दिशां, सम्यक् मार्गः कः अस्ति, सद्मार्गः कः अस्ति, तं मार्गं स मार्गः स मां दर्शयति। पुनश्च लक्ष्यं प्रति, लक्ष्यात् कदाचित् अहं विच्युतः भवामि, यत् लक्ष्यं प्रति अपि सः प्रेरयति एव। अस्तु, अग्रे पश्यन्तु। शिक्षणोद्देश्यस्य अन्तर्गतः त्रयः मुख्यबिन्दवः सन्ति। एकं भवति दिशः इत्युक्ते दिगः, व्यवस्था परिवर्तनम्, अनन्तरं क्रिया। उद्देश्यानां यदा निर्धारणं कुर्मः तदा अस्माभिः किं करणीयमेव, त्रिषु विषयेषु अस्माकं ध्यानं भवेत्। प्रारम्भिकसमये दिशा, वयं केन मार्गेण गच्छामः, अस्माकं यः मार्गः अस्ति इत्युक्ते लक्ष्यप्राप्तिनिमित्तं यत् मार्गः वयं स्वीकृतवन्तः सः मार्गः कियत् सम्यक् अस्ति, सः सन्मार्गः अथवा असम्यक् मार्गः, एतदपि अस्माकं ज्ञातव्यमेव। अतः वदति प्रारम्भिकसमये किम् आवश्यकं, दिशा इत्युक्ते सम्यक् रूपेण दिगं यः दर्शयति। परवर्ती समये यदा वयं दिगं प्राप्तवन्तः तदनुगुणं वयं किं कर्तुं शक्नुमः, आवश्यकपरिवर्तनानि। परवर्ती समये क्रिया इत्युक्ते आवश्यक यत्किमपि परिवर्तनं वा तदनुगुणं वयमपि कार्यं कर्तुमपि शक्नुमः एव। शिक्षणस्य उद्देश्यस्य अन्तर्गते यदि वयं पश्यामः चेत् मुख्यतः त्रयः बिन्दवः सन्ति। प्रारम्भिकसमये दिशा, व्यवस्थितपरिवर्तनम्, अनन्तरं क्रिया, एवं प्रकारेण त्रिषु भागेषु विभक्तः भवति एव। अत्रापि किं भवति, संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये त्रिषु विषयेषु अस्माकं ध्यानं दातव्यं। ते भवन्ति प्रारम्भिकसमये ज्ञानात्मकपक्षः। ज्ञानात्मक उद्देश्यं किम् अस्ति इति पृच्छति। यत्किमपि विषयं वयं पाठयामः तेन छात्रस्य किं किं लाभः भवति, उद्देश्यं किं भवति। प्रारम्भिक उद्देश्यम् अस्ति न ज्ञानात्मक इत्युक्ते ज्ञानस्य अभिवर्धनम् इति। परवर्ती समये अस्ति भावात्मकपक्षः। भावात्मकपक्षे इत्युक्ते छात्रस्य चिन्तनानुगुणं परिवर्तनं भवतु, तदपि अस्माकं लक्ष्यं भवति। तृतीयः भवति मनोगत्यात्मकपक्षः। प्रेरणा स यथा प्राप्स्यति तदर्थमेव किम् आवश्यकं, मनोगत्यात्मकपथः एव आवश्यकमेव। अग्रे पश्यामः ज्ञानात्मक उद्देश्यस्य कानि नाम के बिन्दवः सन्ति तान् एकवारं पश्यामः। संस्कृतशिक्षणस्य ज्ञानात्मक उद्देश्यं किम् अस्ति। ज्ञानात्मक उद्देश्ये सः वदति, तत्र विद्यालये वयं पश्यामः, विद्यालये वयं किं पाठयामः, पञ्चतन्त्रं कथा पाठयामः, हितोपदेशस्य कथा पाठयामः। तस्य लक्ष्यं किम् अस्ति नाम एतः कथा छात्राः पठित्वा संस्कृतं प्रति तेषां रुचिः आगच्छतु। नाम पञ्चतन्त्रहितोपदेशः पठन्ति चेत् ततः ते छात्राणां ज्ञानस्य वर्धनं भवति एव। तत्र यतोहि पशुपक्षिणां चरित्रम् आधारीकृत्य कथाः सन्ति, अतः तेन अपि छात्राणां बहु लाभः भवति। अवगच्छन्ति किल। पञ्चतन्त्रहितोपदेशपाठनस्य लक्ष्यं किम् अस्ति नाम ज्ञानस्य वर्धनं। तत्र पशुपक्षिणां चरित्रम् आधारीकृत्य हितोपदेशपञ्चतन्त्रे एतादृशाः कथाः सन्ति, तेन छात्राणां नाम किं भाषागतज्ञानं वृद्धिः भवति एव। कथा पठितुम् इच्छन्ति तेन व्याजेन अपि किं भवति,
ते विषयस्य विषय इत्युक्ते कथानां नीतिवाक्यपूर्णकथा अपि ते ज्ञातुं शक्नुवन्ति एव। परवर्तिसमये किम् अस्ति, चाणक्यनीतिश्लोकः विदुरनीतिश्लोकान् उक्त्वा सामाजिकमूल्यबोधं जागृतं करणीयं। द्वितीयं लक्ष्यं किं भवति, पञ्चतन्त्रं तु प्रारम्भिकसमये पाठयामः, किन्तु तत्र सुभाषितम् इति अपि एकः विषयः भवति। सुभाषितेषु चाणक्यनीतितः सुभाषितानि भवन्तः पाठयितुं शक्नोति इति वदति, विदुरनीतितः अपि सुभाषितानि अपि पाठयितुं शक्नोति श्लोकाः। अनेन व्याजेन किं भवति, सामाजिकमूल्यबोधं प्रति तस्य जागृतः भवति। चाणक्यनीतिश्लोके विद्या ददाति विनयं विनयात् याति पात्रताम् इत्युक्ते एतादृशानि मातृवत् परदारेषु लोष्ठवत् परद्रव्येषु आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः। कुत्र अस्ति तत्, चाणक्यनीतिमध्ये अस्ति। स वदति एतादृशानि अपि उपयुक्तवाक्यानि नीतिवाक्यानि किं करोति, सामाजिकमूल्यबोधं दर्शयति। मातृवत् परदारेषु अन्यपत्नीं किं कीदृशं पश्यतु, न मातावत् पश्यतु, अन्यद्रव्यमेव लोष्ठवत् पश्यतु। एतादृशानि वाक्यानि उक्त्वा तस्य सामाजिकमूल्यबोधं वयं वर्धयामः एव। अतः पंचतंत्र हितोपदेश चाणक्यनीतिद्वारा वयं छात्राणां ज्ञानात्मककौशलस्य विकासं कर्तुं शक्नुमः एव। पुनश्च वदति, कालिदासादिकवीनां काव्यनाटकानां सम्पर्के सामान्यज्ञानं प्रदानं। कालिदासस्य पुनश्च तादृश एव भाषाः सन्ति एव, एतेषां विषये एतेषां काव्यानां नाटकानां विषये सामान्यलघुपरिचयः इति। मेघदूतः अस्ति, मेघदूतस्य रचनाकारः कालिदासः। स्वप्नवासवदत्तम् अस्ति अथवा स्वप्नवासवदत्तम् अस्ति, तस्य नाटकस्य रचनाकारः भवति एव भासः। अभिज्ञानशाकुन्तलम् अस्ति, तस्य रचनाकारः कालिदासः। एवं प्रकारेण विविधानां कवीनां विषये अपि वयं किं कुर्मः, तत्र सामान्यपरिचयमेव छात्राणां कारयामः एव। एतद् अन्यमेकं कश्चन लक्ष्यं भवति एव। ज्ञानात्मक उद्देश्येषु के सन्ति, पंचतंत्र हितोपदेशं प्रति छात्राणाम् आग्रहसृष्टिः इति एकः विषयः। द्वितीयविषयः भवति चाणक्यनीति विदुरनीति इत्यादीनां श्लोकानां विषये अपि तेषां ज्ञानवर्धनम् इति द्वितीयं लक्ष्यं भवति। तृतीयं भवति, एतत् सर्वं भवन्तः स्मरणे स्थापयन्तु, कदाचित् प्रश्नः अपि भवितुम् अर्हति एव। ज्ञानात्मक उद्देश्यस्य किं किं लक्ष्यं भवति इत्युक्ते पञ्चतन्त्र हितोपदेशं प्रति आग्रहसृष्टिः, चाणक्यनीति विदुरनीति इत्यादि विषये अपि तत्र ज्ञानस्य आवश्यकम् अस्ति। द्वितीयं भवति कालिदास इत्यादीनां कवीनां विषये अपि तेषां नाटकानां विषये अपि सामान्यज्ञानम् इति। एतत् सर्वं किं भवति, अस्माकं ज्ञानात्मककौशलस्य एव लक्षणानि एव सन्ति एव। परवर्ती पश्यन्तु, ज्ञानात्मकविषये तु ज्ञातवन्तः इति लक्ष्यत्रयं भवति, ज्ञानात्मक भावात्मक कौशलात्मक। सम्प्रति भावात्मककौशलानां विषये सामान्यरूपेण पश्यामः एव। भावात्मककौशले किं वदति, छात्राणां संस्कृतभाषया सर्वाङ्गीनविकासाय प्रेरणाप्रदानं। नाम भावात्मकलक्ष्यं किम् अस्ति, संस्कृतभाषाद्वारा छात्राणां कथं सर्वाङ्गीनविकासः भविष्यति तदर्थं वयं प्रयासं कुर्मः, तदर्थं वयं छात्रान् प्रेरयामः अपि। संस्कृतभाषायां कथं छात्राणां सर्वाङ्गीनविकासः भविष्यति तदर्थं छात्राणां किं कुर्मः, अथवा छात्रान् वयं प्रेरयामः। तदर्थं विभिन्नगोष्ठी इत्यादि कर्तुं शक्नुमः, अथवा विद्यालयस्तरे अस्ति अतः सभा इत्यादि कृत्वा तत्र छात्राणां विकासार्थं चिन्तयितुं शक्नुमः, तत्र स्पर्धा इत्यादि कर्तुं शक्नुमः। साहित्य अनुराग उत्पादनम् इत्युक्ते ते साहित्य इत्युक्ते संस्कृतसाहित्ये यथा तेषाम् इच्छावर्धनं भविष्यति तदर्थं प्रयासं कुर्मः। यथा पश्यन्तु, संस्कृतसाहित्ये इत्युक्ते किं, काव्यं नाटकम् इत्यादि सन्ति, सुभाषितानि श्लोकाः कथाः, तत्र तेषां कथं रुचिः आगमिष्यति तदर्थमपि वयं किं कुर्मः, प्रयत्नं कुर्मः। तदर्थं प्रतियोगिता इत्यादिकं कर्तुं शक्नुमः, तेनापि छात्राः आग्रहान्विताः भूत्वा आगमिष्यन्ति। महाभारत रामायण इत्यादि पाठयित्वा देशप्रेमभावना जागृता करणीया। यथा तत्र पश्यन्तु, रामायणे किम् अस्ति, रामादिवत् प्रवर्तव्यं न तु रावणादिवत् इत्युक्ते रामसदृश एव अस्माकं कार्यं करणीयं, न तु रावणवत्। तादृशं चिन्तनं तेषां मनसि स्थापनीयं। रामः कथं पितृ आज्ञां पालनं कृतवान्, भरतः कथं भातृप्रेमं, भरतस्य भातृप्रेम कीदृशी आसीत् इत्यादि विषये कुत्र भवन्तः द्रष्टुं शक्नुवन्ति इत्युक्ते रामायणे एव। महाभारते अपि पश्यन्तु, महाभारते तथैव अस्ति, यः सम्यक् कार्यं करोति सः एव अन्तिमे सफलतां प्राप्नोति। अतः रामायण महाभारतादि इत्यादि विषयान् पाठयित्वा तेषां मनसि देशप्रेमभावना जागृता कर्तुं वयं शक्नुमः एव।
परवर्ती समये अस्ति नीतिवाणी पुस्तकानां पठने उत्साहप्रदानं। यथा नीतिवाक्ये कुत्र वर्तन्ते इत्युक्ते नीतिशतकम् अस्ति, नीतिशतकं पठन्तु इति वक्तुं शक्नुमः। अथवा चाणक्यनीतिः अस्ति तदपि पठितुं प्रेरयितुं शक्नुमः वयम्। अतः वदति नीतिवाणीयुक्तपुस्तकानपि पाठयितुम् अपि अथवा पठनाय अपि वयं छात्रेभ्यः उत्साहं प्रदातुं शक्नुमः। तत् पठनेन कः लाभः अस्ति तदेव वक्तव्यम् अस्ति अस्माकं। परवर्ती समये अस्ति काव्यनाटकादि पठित्वा रसानुभूतिप्राप्ति। काव्यनाटक इत्यादि पठित्वा तत्र यः रसः अस्ति तद् प्राप्तुं वयं वक्तुं शक्नुमः। सर्जनात्मकशक्तेः अभिवृद्धिसाकं शास्त्रानुरागी यथा भविष्यत् तदर्थमपि चिन्ता करणीया अस्ति। सर्जनात्मक इत्युक्ते रचनाक्षेत्रे पुस्तक इत्यादीनां रचना अथवा विषयवस्तुसम्पर्कीय रचना इत्यादि अभिवृद्धि इत्युक्ते विकासेन सह शास्त्र अनुरागे यथा साहित्यशास्त्रमस्ति, दर्शनशास्त्रमस्ति इत्यादिषु अपि तस्य यथा उत्साहः भविष्यति तदर्थमपि वयं प्रयत्नं कर्तुमपि शक्नुमः एव। अतः एतत् केचन किं भवन्ति अस्माकं भावात्मकलक्ष्यं नाम केचन भवन्ति लक्षणानि वयं छात्राणां विकासार्थं किं किं कर्तुं शक्नुमः नाम छात्रेषु स्पर्धा इत्यादि कृत्वा तेषां संस्कृतभाषया तेषां सर्वाङ्गीनविकासं साधयितुं वयं शक्नुमः। साहित्ये अपि तेषाम् अनुरागम् उत्पादयितुमपि शक्नुमः। पुनश्च अग्रे वदति रामायणमहाभारत आदि पठनाय अपि वयं प्रेरयितुं शक्नुमः। नीतिवाणीयुक्तपुस्तकानि अपि पठनाय अपि वयं छात्रेभ्यः प्रेरयितुं शक्नुमः। पुनश्च काव्यनाटकादि पठनाय अपि प्रेरयितुं शक्नुमः। तेन सह पुनश्च किं सर्जनात्मकशक्तिः यथा छात्राणाम् अभिवृद्धिः भविष्यति, पुनश्च छात्राः शास्त्रानुरागी यथा भविष्यन्ति तदर्थमपि वयं प्रयत्नं कर्तुमपि शक्नुमः एव। अतः एते किं भवन्ति काश्चन भावात्मककौशलस्य लक्षणानि एव सन्ति एव। अग्रे पश्यामः परवर्ती लक्ष्यं भवति कौशलात्मकलक्ष्यम् इति। कौशलमिति शब्दस्य अर्थम् एकवारं भवन्तः पश्यन्ति चेत् अवगन्तुं शक्नुवन्ति एव। कौशलमिति शब्दस्य अर्थं भवति किं नाम चत्वारि कौशलानि यथा पठनं, भाषणं, लेखनम् एतत् सर्वं भवति अस्माकं कौशलानि एव, चत्वारि कौशलानि। छात्राणां चतुर्णां कौशलानां कथं विकासं भविष्यति तदर्थमपि शिक्षकस्य कार्यमपि भवति एव। यथा प्रारम्भिकसमये किम् अस्ति स्पष्ट उच्चारणेन सह स्वमनोभावप्रकाशनाय दक्षताप्रदानम् इति एकं लक्ष्यं भवेत् अस्माकं। स्पष्ट उच्चारणं बहवः छात्राः सन्ति पुस्तकं पठितुं न शक्नुवन्ति, ते यथा पुस्तकं पठिष्यन्ति न्यूनातिन्यूनं तेषाम् उच्चारणस्पष्टता भवेत् तदर्थमपि तदपि अस्माकम् एकं लक्ष्यं भवेत् एव। परवर्ती विषये वदति स्वरचितविषयं लेखनेन स विषयहृदयङ्गमकरणं। स यत्किमपि लिखति तद् लेखनेन सह नाम सः लिखति भारतस्य महिमाविषये अथवा भारतदेशविषये स रचनां लिखति, प्रबन्धं लिखति। तद् लेखनेन सह विषयहृदयङ्गमकरणीयम्। अथवा स एकं विषयं दृष्ट्वा अपि लिखति चेत् स विषयः तस्य हृदयङ्गमः भवेत्, तदपि अस्माकं कौशलात्मक इत्युक्ते लेखनकौशलस्य अभिवृद्धिसम्पर्कं वदति। पठितविषयम् आधृत्य सभाकार्येषु सक्रियता प्रदानं। स यत्किमपि पठितवान् तद् नाम आधारं कृत्वा आधाररूपेण सभाकार्येषु यथा स्वस्य विकासार्थं सभा इत्यादि सञ्चालनं कथं वाग्वर्धिनी प्रचलति, कथं नाम सम्भाषणशिबिराणि प्रचलति, कथं स्पर्धा इत्यादि आयोजनं भवति इत्यादि निमित्तमपि स कार्यं कर्तुमपि शक्नोति एव। इदानीं सामान्यरूपेण पश्यामः काश्चन प्रश्नाः सन्ति। शिक्षणस्य कति उद्देश्यानि भवन्ति इति पश्यामः चेत् तत्र शिक्षणस्य नाम किम् उद्देश्यत्रयं भवति। प्रारम्भिकसमये ज्ञानात्मक, द्वितीयं भवति भावात्मक, तृतीयं भवति कौशलात्मक। नैकेषु स्थानेषु कौशलस्थाने मनोगत्यात्मक इति भवति एव, किन्तु अत्र सम्यक् किम् अस्ति ज्ञानात्मक, भावात्मक, अनन्तरं कौशलात्मक इति सम्यक् विकल्पः भवति एव। परवर्ती अस्ति एतत्तु अयं प्रश्नः तु न अभवत् एव, तथापि चर्चां कुर्मः। ब्लूम महोदयानुसारं ज्ञानात्मकपक्षे कति सोपानानि सन्ति? 3, 4, 5, 6। अत्र पश्यामः चेत् तत्र समुचितविकल्पः भवति। बेञ्जमिन् ब्लूम् इति जर्मन् देशस्य कश्चन एव भाषावित् अस्ति, तस्य मतानुसारं किं भवति नाम ज्ञानात्मकस्य 6 सोपानानि सन्ति एव। परवर्ती समये अस्ति अपरः प्रश्नः अस्ति प्रियङ्का लघुशिशूनां कृते सिंहशशककथां वदति। अनेन शिशूनां कस्मिन् क्षेत्रे विकासः भविष्यति तस्य किम् उद्देश्यं च अस्ति। नाम एका शिक्षिका अस्ति प्रियङ्का इति नाम्ना, सा शिक्षिका किं करोति लघुशिशूनां कृते सिंहशशककथां वदति। इदानीं नाम
शिशूनां नाम एतस्य लक्ष्यं किम् अस्ति, तस्य लक्ष्यं किम् अस्ति, किमर्थं सः सिंहशिशुः कथं वदति, एतद् एकवारं पश्यन्तु किं के विकल्पाः सन्ति। ज्ञानात्मक उद्देश्यं, भावात्मकलक्ष्यम् अथवा कौशलात्मक अथवा ए बि इति वदति। कौशलम् इति तु न भवति, यतोहि अत्र किं वक्तुं शक्नुमः, चतुर्णां कौशलानां विषये एव नास्ति, प्रश्नमेव नास्ति। सम्यक् विकल्पं पश्यामः चेत् ज्ञानात्मकम् इति अस्ति। सः किमर्थं वदति कथा इत्यादि इत्युक्ते छात्राः नाम किं पञ्चतन्त्रहितोपदेश इत्यादि कथा पठित्वा तद् आधारीकृत्य तेषां जीवनपरिवर्तनं करिष्यन्ति अथवा जीवनेषु आचरिष्यन्ति। तदर्थमेव सः किं करोति, नाम सिंहशशः कथा इत्युक्ते कुतः अस्ति सिंहशशः कथा, पञ्चतन्त्रात् एव गृहीत्वा एव सः तां कथामेव श्रावयति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति, माधवः कक्षा प्रारम्भे रामायणस्य उदाहरणानि वदति, सः कस्मिन् क्षेत्रे विकासे प्रयत्नशीलः। एकः अस्ति, तस्य नाम भवति माधवः इति। माधवः किमर्थमेव तत्र कक्षायां प्रारम्भिकसमये रामायणस्य उदाहरणानि वदति, तस्य लक्ष्यं किम् अस्ति, ज्ञानात्मक, भावात्मक, कौशलात्मक, ए बि च। अत्र पश्यामः चेत् समुचितविकल्पः भवति द्वितीयविकल्पः भावात्मक इति। भावात्मकलक्ष्यमस्ति तस्य, छात्राः रामायणं नाम रामायणस्य विषये अवगच्छन्तु इति तस्य लक्ष्यं भवति, अतः सम्यक् विकल्पः अत्र किं भवति, भावात्मकलक्ष्यम् इति। परवर्ती प्रश्नः अस्ति, अधस्तनेषु किं भावात्मककौशलस्य अंशः नास्ति, साहित्य अनुराग उत्पादनं, रामायण महाभारत आदि पठित्वा पाठयित्वा इति भवत्, पठित्वा देशप्रेम भावना जागृत करणीया, नीतिवाणी पुस्तकानां पठने उत्साहप्रदानं, स्पष्ट उच्चारणेन सह स्वमनोभावप्रकाशनाय दक्षता प्रदानं। पश्यामः चेत् तत्र समुचितविकल्पः भवति चतुर्थविकल्पः। भावात्मकलक्ष्ये एते त्रयः सन्ति, यथा पश्यन्तु के सन्ति। साहित्यपठनाय वयं किं कर्तुं शक्नुमः, प्रेरणां दातुं नाम शक्नुमः वयं साहित्यपठने द्वारा तस्य संस्कृतं प्रति उत्तमभावना आगच्छति। रामायणमहाभारतादि पठितुमपि वयं तान् छात्रान् प्रेरयितुं शक्नुमः एव, तेन देशप्रेमभावना जागृता कर्तुं शक्नुमः। किन्तु स्पष्ट उच्चारणं पश्यन्तु, स्पष्ट उच्चारणम् आगच्छति एव अस्माकं भावात्मककौशल्ये क्षम्यतां, तत्र कौशलात्मक इति क्षेत्रे आगच्छति एव। कौशलात्मकस्य एव अंशः भवति एव स्पष्ट उच्चारणम् इति। अतः सम्यक् विकल्पः अत्र किं भवति, चतुर्थविकल्पः। परवर्ती प्रश्नं पश्यन्तु, संस्कृतसाहित्यस्य कश्चन अंशं मिता सर्वदा कक्षायाम् उच्चस्वरेण पठति, छात्रनपि पठनाय वदति, अनेन तस्य किम् उद्देश्यं भवति, ज्ञानात्मक उद्देश्यं, भावात्मक उद्देश्यं, कौशलात्मक उद्देश्यं अथवा ए बि च। अत्र पश्यामः चेत् अत्र स्वयं पठति पुनश्च छात्रनपि पाठनाय वदति, उच्चस्वरेण स्वयं पठति, छात्रनपि पाठनाय वदति, अतः सम्यक् विकल्पः भवति कौशलात्मक उद्देश्यम् इति। मित्राणि, एतत् अद्यतन काचन प्रश्नाः आसन्, क्षम्यतां, काश्चन प्रश्नाः आसन्, यान् अपि वयं चर्चां कृतवन्तः, पुनश्च संस्कृत शिक्षणस्य किम् उद्देश्यमस्ति तदैव वयं सम्यक् रूपेण अधीतवन्तः। मिलामः अग्रिमसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। यदि सम्यक् आसीत् तर्हि अन्ये छात्रैः अपि भवन्तः शेर् कर्तुम् अर्हन्ति। नमस्कारः, पुनः मिलामः, तावत्पर्यन्तं शुभरात्रिः।